त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंवारं एकबिल्वं शिवार्पणम् त्रिशाकैर्बिल्वपत्रच्छैः हच्छिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यः एकबिल्वं शिवार्पणम् सालग्रामशिलामेकं जातु विप्राययोर्भयेत् सोमयज्ञामहापुण्यम् एकबिल्वं शिवार्पणम् दन्तकोटिसहस्राणि वाजपेयशतानि च कोटिकन्यामहादानम् एकबिल्वं शिवार्पणम् पार्वत्या स्वेदतोत्पन्नं महादेवस्य च प्रियम् बिल्ववृक्षं नमस्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंवारम् एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपेने आग्रता शिवरूपाय एकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं या पठेच्छिवसन्निधौ सर्वपापविनुर्मुक्तः शिवलोकमवाप्नुयात्।